श्रीगणेशाय नमः। अथ श्रीनारायणास्त्र कवचम्। हरिः ओं। नमो भगवते श्रीनारायणाय। नमो नारायणाय। विश्वमूर्तये नमः। श्रीपुरुषोत्तमाय। पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादशकुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु। हरिः ओं। नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवम् संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राही तु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः
श्रीनारायणार्पणमस्तु। हरिः ओं नमो भगवते श्रीनारायणाय। नमो नारायणाय। विश्वमूर्तये नमः। श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय। चतुरशीतिवातान् अष्टादशकुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय। तत्सर्वं नाशय नाशय। आकर्षय आकर्षय। शत्रून् शत्रून् मारय मारय। उच्चाटयोच्चाटय। विद्वेषय विद्वेषय। स्तम्भय स्तम्भय। निवारय निवारय। विघ्नैर्हन विघ्नैर्हन। दह दह मथ मथ। विध्वंसय विध्वंसय। चक्रं गृहीत्वा शीघ्रमागच्छागच्छ। चक्रेण हत्वा परविद्यां छेदय छेदय। भेदय भेदय। चतुःशीतानि विस्फोटय विस्फोटय। अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन। विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु। हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते। असुरान् जितवान् सर्वान् क्षक्रस्तु बलदानवान्। यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति। यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवम्। संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात्। अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते। किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति। गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत्। अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया। भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च। इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे। पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः। विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन। न भयं तस्य कुर्वन्ति गगने भास्करादयः। भूतप्रेतपिशाचाश्च ग्रामग्राही तु डाकिनी। शाकिनीषु महाघोरा वेतालाश्च महाबलाः। राक्षसाश्च महारौद्रा दानवा बलिनो हि ये। असुराश्च सुराश्चैव अष्टयोनिश्च देवता। सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः। सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः। सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते। उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा। शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः। इदं मन्त्ररहस्यं च नारायणास्त्रमेव च। त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः। आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः। चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः। श्रीनारायणार्पणमस्तु।
हरिः ॐ नमो भगवते श्रीनारायणाय नमो नारायणाय विश्वमूर्तये नमः श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादश कुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु हरिः ॐ नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमे ध्रुवं संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राही तु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः। श्रीनारायणार्पणमस्तु। हरिः ॐ नमो भगवते श्रीनारायणाय
नमो नारायणाय विश्वमूर्तये नमः श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादश कुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवं संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राही तु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः श्रीनारायणार्पणमस्तु। हरिः ओं नमो भगवते श्रीनारायणाय नमो नारायणाय
विश्वमूर्तये नमः। श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादशकुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु। हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवम् संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राहीतु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः श्रीनारायणार्पणमस्तु। हरिः ओं नमो भगवते श्रीनारायणाय नमो नारायणाय विश्वमूर्तये नमः। श्रीपुरुषोत्तमाय पुष्पदृष्टिं
प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादश कुष्ठान् अष्टादश क्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवम् संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राहीतु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः। श्रीनारायणार्पणमस्तु। हरिः ओं नमो भगवते श्रीनारायणाय नमो नारायणाय विश्वमूर्तये नमः। श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां
हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादश कुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवम् संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राही तु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः। श्रीनारायणार्पणमस्तु। हरिः ओं नमो भगवते श्रीनारायणाय नमो नारायणाय विश्वमूर्तये नमः। श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं
चातुरथिकां ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादश कुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमे ध्रुवं संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन् मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राही तु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः श्रीनारायणार्पणमस्तु। हरिः ओं नमो भगवते श्रीनारायणाय नमो नारायणाय विश्वमूर्तये नमः श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान्
अष्टादशकुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवं संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राहीतु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः श्रीनारायणार्पणमस्तु। हरिः ओं नमो भगवते श्रीनारायणाय नमो नारायणाय विश्वमूर्तये नमः श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादशकुष्ठान् अष्टादशक्षयरोगान्
हन हन सर्वदोषान् भञ्जय भञ्जय तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवम् संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राही तु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः श्रीनारायणार्पणमस्तु। हरिः ओं नमो भगवते श्रीनारायणाय नमो नारायणाय विश्वमूर्तये नमः श्रीपुरुषोत्तमाय पुष्पदृष्टिं प्रत्यक्षं वा परोक्षम् अजीर्णं पञ्चविसूचिकां हन हन एकाहिकं द्वयाहिकं त्र्याहिकं चातुरथिकं ज्वरं नाशय नाशय चतुरशीतिवातान् अष्टादशकुष्ठान् अष्टादशक्षयरोगान् हन हन सर्वदोषान् भञ्जय भञ्जय
तत्सर्वं नाशय नाशय आकर्षय आकर्षय शत्रून् शत्रून् मारय मारय उच्चाटयोच्चाटय विद्वेषय विद्वेषय स्तम्भय स्तम्भय निवारय निवारय विघ्नैर्हन विघ्नैर्हन दह दह मथ मथ विध्वंसय विध्वंसय चक्रं गृहीत्वा शीघ्रमागच्छागच्छ चक्रेण हत्वा परविद्यां छेदय छेदय भेदय भेदय चतुःशीतानि विस्फोटय विस्फोटय अर्षवात शूलदृष्टि सर्पसिंहव्याघ्र द्विपद चतुष्पद पदबाह्यान् दिवि भुव्यन्तरिक्षे अन्येऽपि केचित् तान् द्वेषकान् सर्वान् हन हन विद्युन्मेघनदी पर्वताटवी सर्वस्थान् रात्रिदिन पथचौरान् वशं कुरु कुरु हरिः ओं नमो भगवते ह्रीं हूं फट् स्वाहा ठः ठं ठं ठः नमः। एषा विद्या महानाम्नी पुरा दत्ता मरुत्वते असुरान् जितवान् सर्वान् छक्रस्तु बलदानवान् यः पुमान् पठते भक्त्या वैष्णवो नियतात्मना तस्य सर्वाणि सिद्ध्यन्ति यच्च दृष्टिगतं विषम् अन्यदेहविषं चैव न देहे संक्रमेत् ध्रुवम् संग्रामे धारयत्यङ्गे शत्रून् वै जयते क्षणात् अतः सद्यो जयस्तस्य विघ्नस्तस्य न जायते किमत्र बहुनोक्तेन सर्वसौभाग्यसम्पदः लभते नात्र सन्देहो नान्यथा तु भवेदिति गृहीतो यदि वा येन बलिना विविधैरपि शीतं समुष्णतां याति चोष्णं शीतलतां व्रजेत् अन्यथां न भवेद् विद्यां यः पठेत् कथितां मया भूर्जपत्रे लिखेन्मन्त्रं गोरोचनजलेन च इमां विद्यां स्वके बद्धा सर्वरक्षां करोतु मे पुरुषस्याथवा स्त्रीणां हस्ते बद्धा विचेक्षणः विद्रवन्ति हि विघ्नाश्च न भवन्ति कदाचन न भयं तस्य कुर्वन्ति गगने भास्करादयः भूतप्रेतपिशाचाश्च ग्रामग्राही तु डाकिनी शाकिनीषु महाघोरा वेतालाश्च महाबलाः राक्षसाश्च महारौद्रा दानवा बलिनो हि ये असुराश्च सुराश्चैव अष्टयोनिश्च देवता सर्वत्र स्तम्भिता तिष्ठेन् मन्त्रोच्चारणमात्रतः सर्वहत्याः प्रणश्यन्ति सर्वफलानि नित्यशः सर्वे रोगा विनश्यन्ति विघ्नस्तस्य न बाधते उच्चाटने पराह्णे तु सन्ध्यायां मारणे तथा शान्तिके चार्धरात्रे तु ततोऽर्थः सर्वकामिकः इदं मन्त्ररहस्यं च नारायणास्त्रमेव च त्रिकालं जपते नित्यं जयं प्राप्नोति मानवः आयुरारोग्यमैश्वर्यं ज्ञानं विद्यां पराक्रमः चिन्तितार्थसुखप्राप्तिं लभते नात्र संशयः। श्रीनारायणार्पणमस्तु।